प्रिय भक्तों नमस्कार। आज से नवरात्रि प्रारंभ हो रहे हैं। माँ दुर्गा अपने 9 रूपों में प्रत्येक दिन पृथक पृथक रूप में पूजी जाती हैं। आज के दिन माँ शैलपुत्री रूप में पूजी जाती हैं। नवरात्रि के दिनों में माँ दुर्गा जी की पूजा की जाती है। दुर्गा जी की पूजा करने से घर में सुख, शांति, समृद्धि एवं सभी अरिष्ट शांत होते हैं। आज के इस वीडियो में माँ शैलपुत्री के स्तोत्र, मंत्र, ध्यान, कवच का पाठ करेंगे। आइए पाठ श्रवण करते हैं। ओम देवी शैलपुत्र्यै नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। वृषारूढां शूलधरां शैलपुत्रीं यशस्वनीं पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्वनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च। पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च। पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। ॐ श्रीशैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी, ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी, श्रीङ्कार पातु वदने लावण्या महेश्वरी, हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता, फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य, प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं, पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। ॐ श्रीशैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च। पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृता। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च। पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्या महेश्वरी। हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च। पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं। पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्री शैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। पुष्पाञ्जलि। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ॐ श्रीशैलपुत्र्यै नमः। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारिस्थितां प्रथमदुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटा नामालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोचननी त्वं हि परमानन्दप्रदीयमान् सौभाग्य आरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्या महेश्वरी हुङ्कार पातु हृदयं तारिणी शक्तिस्वघृता फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। आरती। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य। पुष्पाञ्जलि नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरी। क्षमा प्रार्थना। आवाहनं न जानामि न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। ओम श्री शैलपुत्र्यै नमः। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ दुर्गे।